ஓம் நமோ வெங்கடேசாய. சென்னை பூக்கடை ஸ்ரீ சென்னகேசவ பெருமாள் திருக்கோயில். மூலவர் கௌதுகர், உற்சவ பேரர், சயன பேரர், பலிபேரர் என பஞ்சபேரர்களால் சிறந்து விளங்கும் இந்த திருக்கோயில் பரம்பரை அறங்காவலர் Manali doctor M R. Srinivasan MDS அவர்கள் நடைபெறவிருக்கும் 2/7/25க்கான கும்பாபிஷேகத்தில் வள்ளல் தன்மையோடு இந்த திருக்கோயில் தோன்ற காரணமாக இருந்த அவரது திருத்தகப்பனார் மணலி சி. ராமகிருஷ்ண முதலியார் அவர்களின் தொடர்பு இன்று சங்கல்பம் அனைவருக்காகும். शुक्लां विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्याये सर्वविघ्नोपशान्तये यस्य विरद वक्त्राद्याः पारिषद्या परश्शतं विघ्नं विघ्नन्ति सततं विश्वक्सेनं समाश्रये। हरिओं तद् श्री गोविन्द गोविन्द गोविन्द। अस्य श्री भगवतो महापुरुषस्य महाविष्णोः आज्ञया प्रवर्तमानस्य यत्प्रवणः द्वितीयपरार्धे श्री श्वेत वराह कल्पे वैवस्वत मन्वन्तरे कलियुगे प्रथमे पादे जम्बुद्वीपे भारतवर्षे भरतखण्डे शकाब्दे मेरोः दक्षिणे पार्श्वे गोदावर्याः दक्षिणे तीरे तोण्डीरमण्डले काञ्चीप्रदेशे अस्मिन् देशे आग्नेयकोणे वर्तमाने व्यवहारिक प्रभवादि षष्ठी संवत्सराणां मध्ये स्वस्ति श्री विश्वावसु नाम संवत्सरे उत्तरायणे ग्रीष्म ऋतौ मिथुनमासे शुक्लपक्षे षष्ट्यां शुभतिथौ वासरः हिन्दुवासर युक्तायां पूर्वफल्गुनी नक्षत्र युक्तायां शुभनक्षत्र शुभयोग शुभकरण एवं गुण सकल विशेषण विशिष्टायाम् अस्यां शुभतिथौ श्रीभगवदाज्ञया भगवते कैङ्कर्य रूपं श्रीमन् नारायण प्रीत्यर्थं धैर्य वीर्य विजय अभय आयु आरोग्य ऐश्वर्याणां अभिवृद्ध्यर्थं समस्त सन्मङ्गल अवाप्त्यर्थं धर्मार्थ काममोक्ष सर्वविध फल पुरुषार्थ सिद्ध्यर्थं श्री शङ्करवल्ली नायिका समेत श्री चन्नकेशव स्वामिनः परिपूर्ण कृपाकटाक्ष फलसिद्ध्यर्थं पूर्णीकृत अग्निष्टोम अखिलाप्त अक्षोर्याम वाजपेय शान्तपन अश्वमेधादि शतकृतु पुण्यफल अवाप्त्यर्थं सर्वयज्ञ फलप्राप्त्यर्थम् अस्य देवदेवस्य भगवतो नारायणस्य श्रियपदेः पुरुषोत्तमस्य श्रीमते अखिलाण्डकोटि ब्रह्माण्ड नायकस्य एतद् चन्नपुरी निवासिनः श्री रङ्गमलवल्ली नायिका समेत श्री चन्नकेशव स्वामिनः अध्वर प्रयुक्त श्रीवैकानस शास्त्रोक्त मार्गेण क्रियमाण महासंप्रोक्षण प्रतिष्ठा देवयजनम् आचार्यमुखेन कारयिष्ये तदङ्गम् आचार्यादि ऋत्विक्वरणं करिष्ये।